69th दशकं रासक्रीडा। केशपाशधृतपिञ्चिका विदति सञ्चलन् मकरकुण्डलं हारजालवनमालिकाललितम् अङ्गरागघनसौरभं पीतचेलधृतकाञ्चिकाञ्चितम् उदञ्चदंशुमणिनूपुरम् रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले कण्ठलोलमणिकुण्डले युवति मण्डले अथ परिमण्डले अन्तरासकलसुन्दरि युगलम् इन्दिरा रमणसञ्चरा मञ्जुळां तदनुरासकेलिमयि कञ्चनाभसमुपादधाः वासुदेव तव भासमानम् इह रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितम् आकलय्य कुतुकाकुला वेशभूषणविलासपेषण विलासिनीशतसमावृता नाकतो युगपदागता वियति वेगतो अथ सुरमण्डली वेणुनादकृततानदानकल गानरागगतियोजना लोभनीय मृदुपादपातकृत ताळमेलनमनोहरं पाणिसंक्वणितकङ्कणं च मुहुरं सलम्बितकराम्बुजं तोणिबिम्बचलदम्बरं भजत रासकेळि रसडम्बरम् श्रद्धया विरचितानुगानकृत तारतारमधुरस्वरे नर्तने अथ ललिताङ्गहार लुलिताङ्गहारमणिभूषणे सम्मदेन कृत पुष्पवर्षमलम् उन्मिषद् दिविशदां कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोह सवधूकुलम् स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमंसमवलम्बते स्म तव तान्तिभारमुकुलेक्षणा काचिताचलितकुन्दला नवपटीरसार नवसौरभं वञ्जनेन तव सञ्चुचुम्बभुजम् अञ्जितोरुपुलकाङ्कुरम् कापि कण्डभुवि सन्निधाय निज कण्डमाकुलितकुण्डलं पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसायनम् इल्दिराविहति मन्दिरं भुवनसुन्दरं हि नटनाल्तरे त्वाम् अवाप्य दधुरङ्गनाः किमु न सम्मदोन्मददशान्तरम् गानमेष विरतं क्रमेण किल वाद्यमेलनमुपारतं ब्रह्मसम्मदरसाकुलाः सदसि केवलं न ऋतुरङ्गनाः नाविदमपि च नेविकां किमपि कुन्तलीम् अपि च कञ्चुलीं ज्योतिषाम् अपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे मोधसीम्नि भुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलिसमृदित निर्मलाङ्गनव धर्मलेश सुभगात्मनां मल्मथासहनचेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिरादधित मारवीरपरमोत्सवान्
खेलिभेद परिलोलिताभिरति लालिताभिः अबलालिभिः स्वैरमीश ननु सूरजापयसि चारुनामविहृतिं व्यधाः काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसित विलासिनी शतविमोहनम् कामिनीरिति हि यामिनीषु खलु कामनीयकनिधे भवान् पूर्णसम्मदरसार्णवं कमपि योगिगम्यम् अनुभावय ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानया भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहि माम् 70th दशकम् इति त्वयि रसाकुलं रमितवल्लभे वल्लवाः कदापि पुरम् अम्बिकाकमितुरम्बिका कानने समेत्य भवता समं निषेव्य दिव्योत्सवं सुखं सुषुपुः अग्रसीत् व्रजपम् उग्र नागस्तदा समुन्मुखमथोल्मुखैः अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरी सुदर्शनधर प्रभो ननु सुदर्शनाख्यो अस्म्यहं मुनीन् क्वचिदपाहसं तैह मां व्यधुर्वाहसं भवत्पद समर्पणादमलतां गतो अस्मीति असौ स्तुवन् निजपदं ययौ व्रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहार धनदानुगः सखिल शङ्खचूडो अबलाः अतिद्रुतम् अनुद्रुतस्त्वम् अथ मुक्तनारीजनं रुरोजित शिरोमणिं हलभृते च तस्याददाः दिनेषु च सुहृजनैः सह वनेषु लीलापरं मनोभवमनोहरं रसित वेणुनादामृतं भवन्तम् अपरीदृशाम् अमृतपारणादायिनं विचिन्त्य किमुनालपं विरहतापिता गोपिकाः भोजराजभृतकस्त्वत कश्चित् कष्टदुष्टपथदृष्टिः अरिष्टः निष्ठुराकृतिः अपष्टु निनादः तिष्ठते स्म भवते वृषरूपी शाक्वरो अथ जगति धृतिहारी मूर्तिम् एष बृहतीं प्रदधानः पङ्क्तिम् आशु परिघूर्ण्य पशूनां छन्दसां निधिम् अवाप भवन्तम् तुङ्गशृङ्गमुखमाश्वभियं तं संगृह्य रभसादिभियं तं
भद्ररूपमपि दैत्यम् अभद्रं मर्दयन्नमदयः सुरलोकम् चित्रमद्य भगवान् वृषघातात् सुस्थिराजनी वृषस्थितिः ऊर्व्यां वर्धते च वृषचेतसी भूयान् मोद इति अभिनुतो असीसुरैः त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयम् इहोक्षविभेति इत्थम् आत हसितैः सह गोपैः गेहकः त्वम् अववातपुरीश